शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये व्यासं वसिष्ठनप्तारं शक्तेः पोत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातं तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकार य शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभ विष्णवे ॐ नमो विष्णवे प्रभविष्णवे, प्रभविष्णवे। श्रीवैशम्पाय न उवाच श्रुत्वा धर्मा शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिर वाच किमेकं दैवतं लोके किं वाप्येकम् परायणम् स्तुवन्तः कङ्कमत्यन्त प्राप्नुर्मान शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्य जन्तुर्जन्म संसार श्रीभीष्म उवाच जगत प्रभु देव देव मनंतम पुरुषोत्तम स्तुवन्नाम सहस्रेण पुरुष सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन् नमस्यं च यजमानस्तमेव च अनादि निधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् श्लोकनाथम् महद्भूतम् सर्वभूत भवोद्भवम् एष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षंस्तवैरच्चेन्नरः सदा परमं यो महत् तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानाम् च मङ्गलम् दैवतं देवतानाम् यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम् मे शृणु पाप यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नाम् सहस्रस्य वेदव्यासो महामुनिः छन्दो नुष्टुप् तथा देव देवकीनन्दनः तृसामाहृदयम् तस्य शान्त्यर्थे विनियुज्यते विष्णुम् जिष्णुम् महाविष्णुम् प्रभु विष्णुम् महेश्वरम् अनेकरूप दैत्यान्तम् नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुच्छन्दः श्रीमहाविष्णु श्रीमन्नारायणो देवता शुद्भवो भानुरिति बीजम् देवकी नन्दन श्रेष्ठेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः शङ्ख बृन्द की चक्रीति कीलकम् शाङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामघ निः ऋतु सुदर्शनकार इति दिग्बन्धः श्री विश्वरूप इति ध्यानम् श्रीमहाविष्णु प्रीत्यर्थे सहस्रनाम जपे विनियोगः ध्यानम् क्षियोगमत् प्रदेशे विलसत् सैकते साथ माला शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुग्धीयूष वर्षैः आनन्दीन पुनीयादरिण शङ्ख वाणि मुकुन्दः यस्य नाभिर्वीरसुर नीलश्चन्द्र सूर्यौ च नेत्रे कर्णावाशा दहनो यस्य वास्तेयमब्भिः अन्तस्थम् यस्य विश्वं सुर नर भोगि गन्धर्व दैत्यैः चित्रं रं रम् रम्यते तं त्रिभुवन वपुषुं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजग शयनं पद्मनाभं सुरेश विश्वारङ्गं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगि हृध्यानगम्यं वन्दे विष्णुं भव भयहरं सर्वलोकैकनाथम् मेघश्यामं प्रीतकंशेयवासं श्रीवत्साङ्कं कर्तुभोद्भासिताङ्गम् पुण्योपेतं पुण्डरीकाय दाक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्त भूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष् शङ्कचक्रम् सकिरीट कुण्डलम् सपीत वस्त्रं सरसि रुभेक्षणम् सहार वक्षस्थलशोभि कौस्तुभम् नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेम सिंहासनोत्तरी आसीनमम्बुदश्याममायताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत् रुक्मिणी सत्यम्या सहितं कृष्णमाश